श्रीजगदम्बार्पणमस्तु। अथ ध्यानम्। मातर्मे मधुकैटभग्निमहिष प्राणापहारोद्यमे हेलानिर्मितधूम्रलोचनवधे हे चण्डमुण्डार्धिनि निःशेषीकृतरक्तबीजधनुजे नित्ये निशुम्भापहे शुम्भध्वंसिनि संहाराशु दुरितं दुर्गे नमस्ते अम्बिके अष्टौ भुजाङ्गीं महिषस्य मर्दिनीं सशङ्खचक्रां शरशूलधारिणीं तां दिव्ययोगीं सगजातवेदसीं दुर्गां सदा शरणमहं प्रपद्ये। महिषमस्तकनृत्तविनोदन स्फुटनन्मणिनूपुरमेखला जननरक्षणमोक्षविदायिनी जयतु शुम्भनिशुम्भनिषूधिनी ब्रह्माण्ये कमलेन्दुसौम्यवदना माहेश्वरी लीलया कौमारी रिपुदर्पनाशकरी चक्रायुधा वैष्णवी वाराही गणघोरगर्गरमुखी दंश्री च वज्रायुधा चामुण्डा गणनाथरुद्रसहिता रक्षन्तु मां मातरः। उद्धतौ मधुकैटभौ महिषासुरं च निहत्य तं धूम्रलोचनचण्डमुण्डक रक्तबीज मुकांश्च तान् दुष्टशुम्भनिशुम्भमर्धिनी नन्दितामरवन्दिते विष्टपत्रयतुष्टिकारिणी भद्रकाली नमोऽस्तु ते। लक्ष्मीप्रधानसमये नवविद्रुमाभां विद्याप्रधानसमये शरदिन्दुशुभ्रां विद्वेषिवर्गविजये पितमालनीलां देवीं त्रिलोकजननीं शरणं प्रपद्ये। चन्द्रहासं त्रिशूलं च शङ्खचक्रगदांस्तथा धनुर्बाणं च मुसलं पिङ्गळं मुष्टिं एव च पाशाङ्कुशपुशुण्डीश्च मुद्गरं परशुं तथा वज्रायुधं च कुन्तं च खट्वाङ्गं च हलायुधं तूणीरं क्षुरिकां मुद्रां तोमरं पानपात्रकं पट्टसं दण्डनागं च कुन्ददन्तौ तथैव च तर्पणं रुद्रवीणां च बिभ्रुद्वा त्रिंशतोस्तलां पद्मरागप्रभां देवीं बालार्ककिरणारुणां रक्तवस्त्रपरिधानां रक्तमाल्यानुलेपनां दशपादाम्बुजां देवीं दशमण्डलपूरितां दशाननां त्रिनेत्रां च समुन्नतपयोधरां एवं ध्यायेन्महाज्वालां महिषासुरमर्दिनीं सर्वदारिद्र्यशमनीं सर्वदुःखनिवारिणीं ब्रह्माण्डमध्यजिह्वां तां महावक्त्रकराळिनीं दशसाहस्रदोर्दण्डां नानाशस्त्रास्त्रधारिणीं विचित्रायुधसन्नद्धां विश्वरूपां शिवात्मिकां दानवान्तकरीं देवीं रक्तबीजवदोद्यतां रक्तवस्त्रधरां चण्डीं भीषणामतिभैरवां सम्पूर्णयौवनां लक्ष्मीं कालिकां कमलाननां मधुकैटभसंहारीं महिषासुरमर्दिनीं चण्डमुण्डशिरश्चेत्रीं सर्वदैत्यनिषूधिनीं रक्तबीजस्य संहन्त्रीं अशेषासुरभक्षिणीं निशुम्भशुम्भमथनीं अशेषायुधभीषणां मगाब्रह्माण्डमालाङ्गीं सर्वाभरणभूषितां वेतालवाहनारूढां सिंहव्याघ्रादिवाहनां नररक्तप्रियां मायां मधुमांसोपहारिणीं यैदं शृणुयान्नित्यं
त्रिसन्त्यं यः पठेन्नरः ऋणकोट्यपहरणं रोगादारिद्र्यनाशनं सर्वसिद्धिकरं पुण्यं सर्वकामफलप्रदं भक्तानन्दकरीं देवीं परब्रह्मस्वरूपिणीं तामष्टादशपीठस्थां त्रिपुरामधिदेवतां वन्दे विश्वेश्वरीं देवीं भुक्तिमुक्तिफलप्रदाम् इदं सप्तशती ध्यानं सर्वरक्षाकरं नृणां रसं रसायनं सिद्ध्येद् गुलिकाञ्चनसिद्धिदं पादुगायुगलं सिद्ध्येत् मन्त्रसिद्धिकरं नृणां सौन्दर्यराजसम्मान पुत्रपौत्राभिवर्धनम् ऐश्वर्यलाभविजय भुक्तिमुक्तिफलप्रदां सदा सन्निहितां लक्ष्मीं चण्डिकां मम देवतां स्मरे नित्यं प्रयत्नेन षण्मासात् प्राप्यते फलं महाभयापहरणं शत्रुक्षयकरं तथा अचलां श्रियमाप्नोति सर्वव्याधिविनाशनम् अन्ते स्वर्गं च मोक्षं च सत्यम् एव न संशयः। ॐ इति ध्यानं सम्पूर्णम्। ॐ श्रीजगदम्बार्पणमस्तु।